मुद्रणम् आरब्धं स्वामीजी। आम् अभवत् एक्सेप्ट्। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। विंशतितमश्लोकतः उच्चारणं कुर्मः। अस्ति भाति प्रियं रूपम् अस्ति भाति प्रियं रूपम् नाम चेत्यं शपञ्चकम् नामचेत्तपञ्चकम् आद्यत्रयं ब्रह्मरूपम् आद्यं ब्रह्मरूपम् जगद्रूपं ततोऽद्वयम् जगद्रूपं ततोऽद्वयम् खवर्निर्जलोर्वीषु खगोळ्वजलोर्वीषु देवतिर्यं नरातिषु देवतिर्यन्नरादिषु अभिन्नाः सच्चिदानन्दाः अभिन्ना सच्चिदानन्दा विद्येते रूपनामनि विद्धेते रूपनामनि उपेक्ष्य नामरूपे द्वे उपेक्ष नामरूपे द्वे सच्चिदानन्द तत्परः सच्चिदानन्दतत्परः समाधिं सर्वदा कुर्यात् समाधिं सर्वदा कुर्यात् हृदये वाथवा बहिः हृदये वाथवा बहिः
समाधिं सर्वदा कुर्यात् हृदये अथवा बहिः। परन्तु समाधिं कर्तुम् अत्र कंडीशन किमस्ति? उपेक्ष नाम रूपेत्वे, नाम च रूपं च इत्यनयोः उपेक्षा करणीया अस्ति। उपेक्षा करणीया अस्ति इत्युक्ते एतद्द्वयं सर्वदा अस्माकं समक्षं भविष्यति एव, द्वे अपि भविष्यतः। अतः एतदेवं नास्ति। एकवारं मुखम् इतः विपरीतं कृतं चेत् एतत् न दृश्यते, तद् दृश्यते, भविष्यति। परन्तु उपेक्षा करणीया भवति। उपेक्षा अपि कदा भविष्यति? यदा सच्चिदानन्दवस्तुनि तत्परता भविष्यति। अन्यथा जगति एव तत्परता स्थास्यति। यतो हि अभ्यासः अस्ति, बहूनां जन्मनाम् अभ्यासः अस्ति जगतः विषयाणां तत्प्राप्त्यर्थम्। अतः यावत् कालपर्यन्तं मोक्ष प्राप्तिः, भगवत प्राप्तिः, ईश्वर प्राप्तिः इति लक्ष्यं न भविष्यति, तावत् कालपर्यन्तम् अनात्म विषयेभ्यः उपेक्षा अपि न भविष्यति इति तात्पर्यमस्ति। अतः नाम रूप इत्यनयोः उपेक्षा करणीया अस्ति। उपेक्षा निमित्तं तदर्थं कतिचन सोपानानि आचार्याः निर्दिशन्ति। तेषु अस्माभिः कानिचन सोपानानि अवलोकितानि। यथा नित्यकर्मानुष्ठानमस्ति, नित्यकर्मानुष्ठानात् धर्मोत्पत्तिः भवति इति एकं दृष्टम्। धर्मोत्पत्तिः भवति चेत् कः लाभः? धर्मोत्पत्तेः पापहानिः भवति। तस्मात् किं? ततः चित्तशुद्धिः, तेन किं? ततः संसार याथात्म्यावबोधः, ततः वैराग्यं, ततः मुमुक्षुत्वम्। एवं अस्माभिः केचन अंशाः दृष्टाः। तेषु वैराग्य विषयकः अंशः इदानीम् अस्माभिः विचार्यते। तेषु अंशेषु चत्वारः अंशाः दृष्टाः सन्। पञ्चमः अस्ति ततः वैराग्यम्। अर्थात् एकवारं संसारः अवगतः चेत्, संसारः अवगतः इत्युक्ते अस्माकं पुरतः विद्यमानं सम्पूर्णमपि ब्रह्माण्डं। विद्वद्भिः वारं वारम् उच्यते यत् पिण्डे तत् ब्रह्माण्डे। अर्थात् ब्रह्माण्डं यैः निर्मितमस्ति अथवा यैः पदार्थैः निर्मितमस्ति तदेव देहस्य अपि निर्माणमस्ति। तेनैव पदार्थेन देहस्य अपि निर्माणम् अस्ति। देहः इत्युक्ते न केवलं स्थूलदेहमात्रं, सूक्ष्मदेहः अपि तैः एव पदार्थैः। अतः भूतभौतिकं, भौतिकम् इति उच्यते। भूतैः उत्पन्नं भौतिकं, भूतैः जातं देहः अपि। एवं एतत् सम्पूर्णम् एतस्य यथार्थतया बोधः ज्ञानं यावत् कालं न भवति तावत् कालपर्यन्तं तस्य पदार्थस्य त्यागः न संभवति। बहवः तादृशाः पदार्थाः सन्ति येषां सेवनेन
हानिः भवति। परन्तु यदि ते पदार्थाः न ज्ञाताः, तेषां के गुणधर्माः, तेषां पदार्थानाम् उत तस्य पदार्थस्य यदि सौन्दर्यता अस्ति, सुन्दरता अस्ति, सौन्दर्यं वर्तते, यदि सुन्दरता अस्ति तर्हि आकर्षणं भविष्यति। परन्तु तस्मिन् सुन्दरे वस्तुनि अपि गुणधर्माः यदि ज्ञाताः, एतत् अयोग्यम् इति, तदा तत् प्राप्तुं प्रवृत्तिः न भविष्यति। अतः पदार्थानां यदा गुणधर्माः अवगताः भवन्ति तदा तेभ्यः दूरे स्थितिः अथवा तत् प्राप्तुं स्थितिः इति संभवति। एवं चेत् संसारस्य याथात्म्यं यदि अवगतम्, अयं संसारः अस्माकं इच्छा द्वारा, कर्म द्वारा प्राप्यते। इच्छा यदि अयोग्यम् अस्ति वस्तु तर्हि इच्छा न भविष्यति, तदा तस्मात् तस्य संसारस्य प्राप्तिः न भवेत्। अतः यथार्थतया योग्यतया यदि संसारः ज्ञातः, अत्र तु सामान्यतया स्थूलवस्तूनां विषये बहु प्रश्नाः न भवन्ति, परन्तु यानि कार्यकरण साधनानि सन्ति, कार्यकरणानि सन्ति, एतानि यानि सङ्घातः यः अस्ति देहः, तत्र मनः बुद्धिः इन्द्रियम् एतत् सर्वमपि तेषु यः अहङ्कारः तादात्म्यं, तत्तादात्म्यं सः अहङ्कारः तावत् कालं दूरं भवितुं नार्हति यावत् कालम् इन्द्रियादीनां मनः बुद्धिः इत्यादीनां धर्मः नावगम्यते। अतः तदवगमनम् आवश्यकमस्ति। तदवगतं चेत् ततः वैराग्यं संभवति। कः पदार्थः एतस्मिन् मार्गे, आध्यात्मिक मार्गे, कः विषयः योग्यः, कः अयोग्यः, कः विषयः साधनीभूतः अस्ति, साधनरूपेण भवितुम् अर्हति, कः विषयः अत्र बाधात्मकः अस्ति, बाधारूपः भवितुम् अर्हति। अतः एतत् अवगत्य ज्ञात्वा एव तत्तत् विषयं प्रति अस्माकं वैराग्यम् उत्पद्यते। अतः उक्तं संसारस्य याथात्म्यावबोधानन्तरं वैराग्यमिति। ततः वैराग्यं। वैराग्यम् इत्युक्ते किमस्ति? वैराग्यम् एक्चुअली इट्स ए टर्निंग पॉइंट। एतावता अस्माकं प्रवृत्तिः जगति जगतः विषयेषु आसीत्। इतः परम् अस्माकं प्रवृत्तिः एतान् विषयान् त्यक्तुं भविष्यति। अतः यद् ग्रहीतुं मनः भवति स्म, इदानीं तत् त्यक्तुं मनसः निर्माणम् इत्युक्ते तस्मात् अस्माकं दूरं गमनमिति। एतदर्थमेव उच्यते एतद् एकं तादृशं पॉइंट अस्ति येन अस्माभिः अस्माकं जीवनस्य व्यवहारः परिवर्त्यते इति। आहत्य अत्रापि विचारस्य आवश्यकता भवति। वयं चिन्तयामश्चेत्, अहं बहुवारं वदामि, जनानां जिह्वायाः उपरि नियन्त्रणं नास्ति। जनानां चक्षुरिन्द्रियस्य उपरि नियन्त्रणं नास्ति। जनानां श्रोत्रेन्द्रियस्य उपरि नियन्त्रणं नास्ति। एवं अन्यानि अपि इन्द्रियाणि सन्ति, तत्र नियन्त्रणं नास्ति। सदा सर्वदा किम् अनुभूयते? एतत् मया न भुक्तम्, एतत् मया न भुक्तम्, एतत् मया न भुक्तम्, एतदहं प्रप्रथमं पश्यामि,
एतदहं प्रथमवारं खादामि एवं जनानां चिन्तनं भवति। मया स्वर्गलोकः न दृष्टः, मया अमुकलोकः न दृष्टः, अमुकं न दृष्टम्, अमुकं प्रथमवारं पश्यामि। यदि विचारं कुर्मः तर्हि अस्माकम् एषा यात्रा, एषा यात्रा इत्युक्ते इदानीम् अस्माकम् अयं देहः अस्ति, एतस्मात् पूर्वजन्मनि अन्यः देहः आसीत्, तस्मात् पूर्वम् अन्यः देहः आसीत्, तस्मात् पूर्वम् अन्यः देहः आसीत्। किं प्रप्रथमं मनुष्य शरीरम् इदानीं प्राप्तमस्ति, नृदेहः प्रप्रथमतया प्राप्तः इति नास्ति। यतोहि नृदेहद्वारा एव, मनुष्यदेहद्वारा एव यानि जातानि कर्माणि भवन्ति, तस्मात् पुनः एतादृशं शरीरम् अथवा अन्यत् शरीरं प्राप्यते। तैः कर्मभिः एव तेषां फलमेव तत्फलैः एव प्राप्यते। एवं चेत् एतस्मात् पूर्वम् अस्माभिः नृदेहः प्राप्तः आसीत् इति सिद्धं भवति। एवं यदि पूर्वं नृदेहः प्राप्तः तर्हि तस्य अर्थः अस्ति तस्मात् पूर्वमपि नृदेहः प्राप्तः, तर्हि तस्मात् पूर्वमपि नृदेहः प्राप्तः। अतः सर्वदेहानां कृते मूलं कारणं तु नृदेहः एव अस्ति, मानवशरीरमेव अस्ति। एवं चेत् मानवशरीरं प्राप्य अथवा अन्यशरीरं प्राप्य अस्माभिः कतिवारं जगति सर्वविषयाणां भोगः कृतः अस्ति। अस्माभिः स्वर्गः अपि गतः स्यात् अथवा अस्ति इति वक्तुं शक्यते। स्वर्गविषयभोगः अपि कृतः, अन्यविषयाणाम् अपि भोगः कृतः। तथा चेत् तादृशं किम् ऐटम् अवशिष्टं यत् अस्माभिः न भुक्तं, न प्राप्तं, न दृष्टम्। यदि विधाता पुनः सृष्टि निर्माण समये पूर्व सृष्टौ यदासीत् तदेव सृजति, तर्हि विधाता पूर्व सृष्टेः अपेक्षया नूतनं किं सृजति? एतदेव किल। अतः किंचित विचारं कुर्मः चेत् किं न दृष्टं, किं न भुक्तं, नास्ति तादृशं किमपि यस्य भोगः अस्माभिः न कृतः। चक्षुरिन्द्रियद्वारा भोगः, श्रोत्रेन्द्रियद्वारा भोगः, स्पर्शेन्द्रियद्वारा भोगः, रसनेन्द्रियद्वारा भोगः, उत जननेन्द्रियद्वारा भोगः, न किमपि अवशिष्टमिति। एवं विचारः क्रियते चेत् अलम पर्याप्तम् इति बुद्धिः भवेत् खलु। अतः यथार्थतया ज्ञातं चेत् अलम बुद्धिः भवति। अपरं किम्? एतेषां कारणातेव अहं वारं वारं दुःखं प्राप्नोमि इति विचारः क्रियते चेत् अलम बुद्धि भविष्यति। एतेषां कारणातेव इदानीं सुखमिति अनुभूयते, परं गच्छता कालेन तदपि दुःखमेव भवति इति बुद्धिः तत्र प्राप्यते। इत्युक्ते तत्रापि अलम बुद्धिः भवति। अलम बुद्धिः एव वैराग्यस्य लक्षणम्। इत्युक्ते एतत् मह्यं न आवश्यकम्, एतस्य आवश्यकता नास्ति। अन्ततो गत्वा देहसञ्चालननिमित्तं यदावश्यकम् अस्ति तत्तु एवमपि प्राप्यते एव। प्रारब्धानुगुणमेव सर्वैः प्राप्यते, अन्यत् किमपि नास्ति।
अस्माकं यथा प्रारब्धं तथैव प्राप्तिः। अतः वैराग्यं तदा एव सम्भवति यदा भूत भौतिकानां सर्वेषां पदार्थानां विषये अस्माकं बोधः अस्ति, अयमेव अनात्मा, अहं मम स्वरूपतः अहं कः इति। अनन्तरं कान् विषयान् स्वीकृत्य अथवा कान् स्वीकृत्य इत्युक्ते अनात्मनः स्वीकृत्य अहं स्वात्मानम् इदानीं यदा पश्यामि तदा अनात्म त्यागाय इत्युक्ते आत्मनि अवस्थितिं प्राप्तुम् अनात्मनः अपि अवबोधः आवश्यकः भवति, अन्यथा वैराग्यं न सम्भवति। अतः वैराग्यस्य कृते जगतः अनात्मनः याथात्म्यावबोधः आवश्यकः भवति। तस्मात् एव वैराग्यम्। अपरं किम्? मुमुक्षास्ति चेत् सदा सर्वदा चिन्तनीयं कथं तरेयं भवसिन्धुमेतत्, सः एव विचारः करणीयः। संसारसागरे पतितः चेत् अहम् एतस्मात् सागरात्, समुद्रे पतितः चेत्, सागरे पतितः, कूपे पतितः चेत् अथवा मार्गे भ्रष्टः चेत् तस्य का चिन्ता भवति? अहं कथम् इतः बहिर्गच्छेयम्, अहं कथम् इतः दूरं गच्छेयम्, कथम् इतः पारं गच्छेयम्। तथैव संसारसागरः अस्ति, संसारसागरे इदानीं पतितश्चेत् तेन किं चिन्तनीयम्? अहं कथं भवसागरं तरेयम्, भवसागरात् पारं गच्छेयम् इत्येव। अतः तदेव चिन्तनमिति। एतत् कदा भवति? अहम् एतत् सिन्धुः एषः यः अस्ति, एतं भवसिन्धुम् अहं कथं तरेयम् इति विचारः कदा गच्छति? यदा स्वात्मानं किं चिन्तयति? संसारदावानलतापतप्तः, संसारः अयं दावानलः अस्ति, दावानलतापतप्तः अहम् इति बोधः चेत् सः तस्मात् बहिर्गन्तुं चिन्तयेत् खलु। अन्यथा यदि संसारे एव आनन्दः अस्ति, अस्माकं पुराणेषु बहूनि उदाहरणानि, दृष्टान्ताः, कथाः एतदर्थमेव आगच्छन्ति। उदाहरणं यथा विष्णोः एकः अवतारः अस्ति सूकररूपेण। सूकराणां धर्मः कः इति? मलिनं जलं तत्र वासः, तत्रैव स्नानं, परिवारेण सह रमणं। विष्णुः सूकरावतारं स्वीकृत्य अनन्तरं तत्रैव रमति स्म, तस्य रमणमासीत्, रमते स्म। अन्ततो गत्वा पर्याप्तम् अभवत्, अवतारस्य कार्यमपि समाप्तम्। इदानीं विष्णुना वैकुण्ठं प्रत्यागन्तव्यं, क्षीरसागरम् आगन्तव्यम् इति। अतः सर्वे महादेवं प्रार्थितवन्तः। अस्तु इति कृत्वा महादेवः आगत्य वदति, नारायण पर्याप्तम् अभवत्, इदानीं गच्छामः इत्युक्ते नारायणः तत्र किमर्थं रमते स्म? आनन्दः आसीत्। पर्याप्तम् अभवत् इति केनचित् वक्तव्यम्। वयमपि नारायणांशाः एतस्मिन् संसारे जगति रमामः, अस्माकं रमणं प्रचलति, परन्तु एतत् पर्याप्तम् इति बोधः तु आवश्यकः अस्ति, अन्यथा मुमुक्षुत्वं कथं सम्भवति? अतः वैराग्यानन्तरमेव अलम बुद्ध्यानन्तरम्, अलम बुद्धिप्राप्त्यनन्तरमेव मुमुक्षुत्वं तस्य जागृतं भवति। अतः तस्मात् तदनन्तरम् अग्रिम अंशः अस्ति मुमुक्षुत्वं। मोक्षो मे भूयात् इति दृढेच्छा। कुत्र आगतम् एतत्? स्मर्यते? तत्त्वबोधे आसीत् खलु।
मोक्षो में भूयादिति दृढ़ेच्छा, अर्थात तस्य एषा दृढ़ इच्छा, का दृढ़ इच्छा, मम मोक्षः भवेदिति। यतो हि एतस्मिन् संसारे दावानले तापतप्ते जीवने तेन कुत्रापि सुखं नानुभूयते। अतः तस्मात् यदा विश्रांतिः नास्ति चेत् तस्मात् श्रान्तिं शान्तिं प्राप्तुं तस्य इच्छा भवेत्, मुक्तिं प्राप्तुं तस्य इच्छा भवेत्। इच्छा भवति चेत् तदर्थं प्रयासः अपि क्रियते, प्रयत्नः अपि क्रियते। इत्युक्ते कथनेन तु मुमुक्षुत्वम् इत्युक्ते मोक्षार्थं दृढ़ इच्छा इति कथनं पर्याप्तम्, परन्तु उदाहरणैः ज्ञातव्यं चेत् दृढेच्छा इति कथम् अवगन्तुं शक्यते। कानिचन दिनानि मोक्षमार्गे प्रवृत्तः अनन्तरं त्यजति, एवं चेत् दृढेच्छा अस्ति वा इति नास्ति। अथवा प्रतिदिनं किञ्चित् कालं प्रयासं करोति, किञ्चित् कालम् इत्युक्ते 24 घण्टानाम् अहोरात्रं भवति, तत्र घंटा अथवा घंटाद्वयं घंटात्रयं तेन प्रयतते अधिकाधिकम्। अनन्तरं मया बहु कृतम् इति चिन्तयति चेत् कथं सः मुक्तः भवेत्, तस्य मोक्षार्थं दृढेच्छा इति कथं वक्तुं शक्यते। प्रातः उत्थानं न संभवति, ब्राह्ममुहूर्ते उत्थाय तेन यदि ध्यानं न क्रियते, जपः न क्रियते, आत्मचिन्तनं न क्रियते, एवं चेत् प्रातः उत्थानं न संभवति इत्यर्थः। यदि प्रातः उत्थानं कर्तुं न शक्यते तर्हि तस्य मुमुक्षुत्वं कुत्र अस्ति। यस्य मुमुक्षुत्वम् अस्ति तस्य निद्रा एव न भवति। कदा अहं मुक्तः भवेयं, कदा अहं मुक्तः भवेयं, कदा अहं मुक्तः भवेयम् इति धिया तेन प्रयासः करणीयः भवति, अन्यथा मुक्तः भवितुं नार्हति, केवलं कथनमेव। अतः दृढेच्छा अस्ति वा इति प्रश्नचिह्नं भवति। यथा विवेकानन्दः रामकृष्ण पुरतः गत्वा अहम् ईश्वरं प्राप्तुमिच्छामि इति वदति। प्रश्नान् भवन्तः जानन्ति। तदा सः एकम् उपायं करोति, अस्तु भवान् प्राप्तुम् इच्छति, प्राप्तुं शक्नोति, आगच्छतु मया सह। अनन्तरं सागरे यत्र निमज्जनं कर्तुं शक्यते तावत् जलं यत्र आसीत् तत्र गत्वा अनन्तरं सः वदति इदानीं निमज्जनं करोतु। यदा सः निमज्जनं करोति तदा उपरिष्टात् तस्य शिरसः उपरि भारं हस्तं स्थापयित्वा सः बहिर्न आगन्तुं न शक्नुयात् तथा करोतु। श्वासः ग्रहीतुं न शक्यते, श्वासं न गृह्णाति। अन्ततो गत्वा कथमपि अहम् एतस्मात् बहिरागच्छेयम् इति तस्य समग्रे शरीरे, न केवलं शरीरे, बुद्धौ, मनसि, इन्द्रियेषु सर्वेषां प्रवृत्तिः किं भवति, बहिरागमनाय। किञ्चित् कालानन्तरं यदा त्यजति तदा सः वदति, अरे भवान् तु भवान् मारितवान् एव आसीत्। तदा सः वदति, यदा जले आसीत् मृत्युः सन्निकटम् इति अनुभूयते स्म, तदा बहिरागमनाय भवता प्रयासः कथम् आसीत्। तावान् प्रयासः अपेक्षितः भवति, मनसि तादृशी बुद्धिः, तादृशं मनः अपेक्षितं भवति, तादृशी बुद्धिः अपेक्षिता भवति, तदा एव प्राप्यते। एतदेव उच्यते तीव्रेच्छा, मोक्षो में भूयादिति दृढ़ेच्छा। एवं अस्ति चेत् मोक्षः संभवति। अर्थात मोक्षस्य दृढ़ेच्छा अस्ति चेत् अग्रे उपायं चिन्तयति। कः उपायः, कथं प्राप्यते,
शास्त्राध्ययनेन शास्त्र शास्त्राध्ययनं कथं प्राप्यते गुरुमुखात् तादृशः कः तस्य अन्वेषणं गुरुप्राप्तिः गुरूपसदनं तत्र गत्वा यथा लक्षणानि उच्यन्ते शिष्याणां मोक्षज्ञानाय मोक्षं प्राप्तुम् आत्मज्ञानं प्राप्तुं तथा तेन तस्मिन् स्वस्य एतान् गुणान् एते ये गुणाः सन्ति तेषां गुणप्रकटनं गुरूणां पुरतः अर्थात् गुरोः प्रसन्नता इदानीम् अयम् अधिकारी अस्ति अयं तादृशः एव जनः अस्ति यस्य मोक्षाय तीव्रेच्छा अस्ति इति अवगच्छति चेत् गुरुः तं उपदिशति अतः एतदर्थं यदा मुमुक्षुत्वं प्राप्यते तदनन्तरम् अग्रिमसोपानं भवति तदुपाय पर्यवेक्षणम् इत्युक्ते मोक्षं प्राप्तुम् उपायस्य अन्वेषणं करोति उपायम् अन्विषति तत् तस्य कृते प्रामुख्यं भवति इत्युक्ते उपायम् अन्विषति अर्थात् आचार्यं प्राप्नोति गुरुं प्राप्नोति ततः सः प्रयत्नं करोति परन्तु तस्मात् पूर्वं तदपि चिन्तयति अयमेव गुरुः कथम् उपायं सूचयितुं शक्नोति किमहं जपद्वारा ध्यानद्वारा अर्चनाद्वारा पूजाद्वारा अनुष्ठानद्वारा उपवासद्वारा व्रतैः किमहं प्राप्तुं न शक्नोमि तदा तेन अवगम्यते एतैः सर्वैः अपि साधनैः अहं लोकान् स्वर्गादि लोकान् प्राप्तुं शक्नोमि अहं तादृशं सुख साधनं प्राप्तुं शक्नोमि परन्तु एते लोकाः एतानि सुख साधनानि अन्ततो गत्वा तु संसारान्तर्गतानि एव अतः तेन तत् भोक्तुं जन्म स्वीकरणीयम् जन्म स्वीकृतं चेत् मरणं निश्चयेन पुनः जन्म अतः पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इत्युक्ते स्थितिः तु सा एव अस्ति तस्मादेव मुण्डकोपनिषदि उच्यते यदा मुमुक्षुत्वं भवति तदा कथं भवति मुमुक्षुत्वं सः विचारं करोति किं विचारं करोति परीक्ष्य लोकान् कर्मचितान् ब्राह्मणः निर्वेदमायादिति मन्त्रः अस्ति तत्र एतस्य लोकस्य सम्यक् परीक्षणं करोति यथा अस्माभिः कृतम् अनन्तरं सः एकं निर्णयं गृह्णाति किं तत् एतैः सर्वैः कर्मभिः अस्माभिः मोक्षः न प्राप्यते अकृतेन अकृतं कृतेन कर्मणा अकृतं प्राप्तुं न शक्यते अकृतम् इत्युक्ते मोक्षः मोक्षं कर्मभिः कृतेन कर्मणा न शक्यते इति वदति बृहदारण्यकेऽपि उच्यते तद्यथेह कर्मचितो लोकः क्षीयते अर्थात् यथा अत्र कर्मचितः लोकः अयं क्षीयते तथैव पुण्यलोकः स्वर्गलोकः अपि क्षीयते इत्युक्ते महता पुण्यपुण्येन स्वर्गादिलोकः प्राप्तः चेत् सः लोकः अपि नष्टः भवति इत्युक्ते ततः अपि पुनरागमनं भवत्येव एवं तेन निरन्तरं यदा विचारः क्रियते विचारं कृत्वा तद्विषये प्रयासः क्रियते आचार्यः प्राप्यते आचार्यं प्राप्नोति परन्तु आचार्यं यदा प्राप्नोति तस्मात् पूर्वं तेन मनसि केचन निर्णयाः करणीयाः भवन्ति के ते निर्णयाः कथं तदेव तस्य अग्रिमसोपानं भवति सर्वकर्म तत्साधनसन्न्यासः यतो हि कर्माणि एव कारणानि सन्ति जगत्प्राप्त्यर्थम् अतः
कर्माणि विचिन्त्य करणीयानि इति क्रमेण कृत्वा सर्वकर्मफलसन्न्यासः करणीयः। सर्वकर्मफलसन्न्यासं करोति चेत् सर्वकर्माणि स्वयमेव न्यूनानि भवन्ति, अन्ततो गत्वा सर्वकर्माणि अपि त्यक्तानि भवन्ति। अतः सर्वकर्म तत्साधनसन्न्यासः। तत्साधनमर्थात् कर्माणि कर्तुं यज्ञयागादिकं स्वर्गं प्राप्तुं स्वर्गमिति कर्मणा प्राप्यते। अतः तदर्थं कर्म अर्थात् यज्ञं कर्तुं पुनः तत्साधनानि आवश्यकानि भवन्ति बहूनि। एतदेव उच्यते तत्सर्वकर्म तत्साधनसन्न्यासः इति। साधनं नाम सामग्री। यथा सामान्यकर्म निमित्तं सामग्री, यथा क्षुधानुवृत्त्यर्थं भोजनं कर्तुं पक्तुं किं करणीयमस्ति? वस्तूनि आवश्यकानि। तण्डुलः आवश्यकः, सूपः आवश्यकः। तद्वत् इत्युक्ते एवं तेन जीवने क्रमेण आरम्भे अनावश्यककर्मणां त्यागः, अत्यावश्यककर्माणि एव भवन्ति। अत्यावश्यककर्मसु अपि कर्मयोगभावनया कर्माणि भवन्ति। इत्युक्ते ईश्वरार्पणबुद्ध्या कर्माणि भवन्ति। ईश्वरार्पणबुद्ध्या कर्माणि कुर्वन्नेव सः इतोपि यदा विवेकं करोति, विचारं करोति, तदा सः कर्मफलसन्न्यासं करोति। कर्मफलसन्न्यासं करोति, कर्मफलत्यागं करोति, तदा एव तस्य सर्वाणि कर्माणि निष्कामकर्माणि भवन्ति। अर्थात् रहितं यत् कर्म अस्ति फलमेव कामना अस्ति, तस्य कामना नास्ति। अतः निष्काम कर्माणि भवन्ति। निष्काम कर्माणि अन्तः शुद्ध्यर्थम् अत्यन्तम् उपयुक्तानि भवन्ति। अन्यानि कर्माणि अपि अन्तः शुद्ध्यर्थं सन्ति, परन्तु साक्षात् अन्तः शुद्धि साधनं निष्काम कर्माणि भवन्ति। अन्तः शुद्ध्यर्थरमेव शास्त्रावबोधः तात्पर्यावबोधः तस्य भवति। अतः तात्पर्यावबोधार्थम् इदानीं यदा स्थितिः अभवत् तस्य तात्पर्यावबोधार्थम् इत्युक्ते नास्था धर्मे वस्तुनिचये नैव कामोपभोगे। एषा स्थितिः अस्ति। नास्था धर्मे वस्तुनिचये नैव कामोपभोगे, अर्थात् तस्य आस्था इदानीम् आं पुण्यार्जनं करोमि इति नास्ति। वस्तुनिचयः, अहं वस्तूनां संग्रहं करोमि। संग्रहः किमर्थं? पुण्यार्थमपि दानार्थमपि किमपि निमित्तं भवितुमर्हति, तदपि तस्य नास्ति। नैव च कामोपभोगे, कामोपभोगार्थमपि तस्य आस्था इदानीं नास्ति। आस्था कुत्र अस्ति? एकमात्रं मोक्षप्राप्त्यर्थमेव तस्य आस्था अस्ति। अर्थात् परम पुरुषार्थ प्राप्त्यर्थमेव तस्य आस्था इति तात्पर्यम्। एषा स्थितिः प्राप्ता चेत् अग्रिमसोपानं भवति योगाभ्यासः। अस्माभिः यथा उक्तम्, एतस्मात् पूर्वं गुरूपसदनम् आचार्यप्राप्तिः इति सोपानम् आगतम्। इतः परं किमस्ति? आचार्योपदेशानुसारम् आध्यात्मिकयात्रा निमित्तम् आचार्यैः यद् यत् निर्दिष्टं तस्य जीवने आधानम्। इदानीम् अति सरलतया अवगन्तव्यं चेत् अष्टाङ्गयोगः, योगाभ्यासः इत्युक्ते ध्यानार्थं शरीरस्य स्थितिः अपि आवश्यकी अस्ति। एकम् आसनं स्वीकृत्य यदि उपवेष्टुं सामर्थ्यं नास्ति तर्हि ध्यानं कथं करिष्यति? यदि तस्य देहे उपवेशन समये देहे वेदना अस्ति चेत् तस्य मनः कुत्र भविष्यति? यत्र वेदना अस्ति देहे तत्र भविष्यति, उत परमात्मनि। एकाग्रता तदा एव संभवति यदा देहः तदर्थं सज्जः भवति, सिद्धः भवति।
अतः आसनसिद्धिः आवश्यकी अस्ति। 5 निमेषाणां 10 निमेषाणां घण्टात्मकं वा कार्यम् एतत् नास्ति। एतत् कार्यं न्यूनातिन्यूनम् 8 घण्टात्मकं 9 घण्टात्मकं 10 घण्टात्मकं कार्यम् अस्ति। एवं कृत्वा दिनम् एकदिनं दिनद्वयं कतिचन दिनानि यदा एवं तस्य सामर्थ्यं वर्धते तदा तस्य समाध्यवस्था भवति। अतः एतत् श्रुत्वा एवमेव शक्यते इति नास्ति। एतदर्थम् अष्टाङ्गयोगस्य साधना तेन करणीया भवति। अष्टाङ्गयोगसाधनायाम् अस्माभिः श्रुतं तेषु बहवः अंशाः आगच्छन्ति। यम नियमादिकं प्राप्यते एव। अष्टाङ्गयोगेषु किं किम् अस्ति? यमः, नियमः, आसनम्। यमनियम प्राप्तिः अस्ति। पूर्वम् अस्माभिः यद् विचारितं तेन यमनियम प्राप्तिः सञ्जाता। ततः आसनम् अर्थात् आसनसिद्धिः। किमर्थं? बहुकालं यावत् एकस्मिन् आसने उपवेष्टुं तस्य सिद्धिः भवेत्। आसन परिवर्तनं यदि करोति तर्हि समग्र तस्य ध्यानचेतनायाः परिवर्तनं भवति। अतः आसनसिद्धिः आसनम्। इदानीं तु आसनम् एव अष्टाङ्गयोगः इति चिन्तयति। अहं किं करोमि? योगा करोमि। योगा करोमि इत्युक्ते 1 घण्टात्मकं वर्गं गच्छति, योगासनवर्गं गच्छति। अथवा किञ्चित् 5 निमेषाणां 10 निमेषाणां किमपि किञ्चित् प्राणायामं करोति, अनन्तरं किं करोति? योगा करोति। योगा नास्ति, आसनं करोमि इति वक्तुं शक्यते। प्राणायामं करोमि इति वक्तुं शक्यते। योगा तु तदा एव भवति यदा अष्टाङ्गसहितं भवति, तदा एव योगः इति उच्यते। अतः योगाभ्यासः इत्युक्ते तेन आसनसिद्ध्यनन्तरं प्राणायाम प्राणसिद्धिः, प्राणेषु तस्य नियन्त्रणं प्राणसिद्धिः। अतः आसनं प्राणायामः। प्राणायामानन्तरं प्रत्याहारः स्मर्यते वा? प्रत्याहारः। प्रत्याहारः इत्युक्ते किम्? इन्द्रियेषु नियन्त्रणम्, इन्द्रियाणां निग्रहः, प्रति आहरणम्। मनः गच्छति तस्य प्रति आहरणम्, इन्द्रियाणि गच्छन्ति तेषां प्रति आहरणम्, बुद्धिः गच्छति प्रति आहरणम्, चित्तं प्रति आहरणम्। अतः मनोबुद्धिचित्तादीनाम् इत्युक्ते अंतःकरणानां प्रत्याहारः। यदा प्रत्याहारः भवति तदा अनन्तरं किं? धारणा। धारणा। धारणा इत्युक्ते चित्तस्य देशबद्धधारणा इत्युक्ते एकाग्रतायै अभ्यासः इत्येव धारणा अस्ति। एकं विषयं स्वीकृत्य तत्र एव तस्मिन् विषये एव सदा सर्वदा मनसः स्थितिः, बुद्धेः स्थितिः इति धारणा। धारणा तदनन्तरं ध्यानम्। अर्थात् ध्यानस्य कृते तदा योग्यता आगच्छति यदा एते अंशाः इत्युक्ते एते 6 अंशाः यदा प्राप्ताः भवन्ति तदा 7मः अंशः भवति ध्यानम्। यदा ध्याने तस्य अभ्यासः भवति तदा एव सः समाधिं प्रति गन्तुं शक्नोति। अतः अष्टाङ्गयोगः इत्येव अत्र योगाभ्यासरूपेण सूचितः भवति। इत्युक्ते गुरुः यथा वदति एवं चेत् एषा स्थितिः इत्युक्ते अन्तःशुद्धिः, स्थूलदेहस्य स्थितिः, सूक्ष्मदेहस्य स्थितिः, अंतःकरणानां स्थितिः, पुनः अंतःकरणशुद्धिः। एतत् स्वयं प्राप्तं चेत् किं भवति? अग्रिमसोपानम् अस्ति चित्तस्य प्रत्यक्प्रवणता। एवं चेत् तस्य चित्तं यदस्ति तस्य प्रचित्तस्य प्रत्यगात्मानं प्रति, प्रत्यक्प्रवणता इत्युक्ते प्रत्यगात्मानं प्रति तस्य प्रवणता इत्युक्ते तस्मिन् तस्य स्थितिः सम्भवति।
भवति। प्रत्यक् प्रवणता नास्ति चेत् ध्यानं स्थिरं न भवति। अन्यथा नेत्रे निमील्य उपविष्टः किमपि किमपि चिन्तयति, किमपि किमपि विचारयति इति स्थितिः भविष्यति। अतः चित्तस्य प्रत्यक् प्रवणता, प्रत्यक् प्रवणता इत्युक्ते प्रत्यगात्मानं प्रति अभिमुखता। अभिमुखता इत्युक्ते प्रत्यगात्मानं प्रति चित्तस्य गतिः इति तात्पर्यम्। एवं चित्तस्य प्रत्यक् प्रवणता प्राप्ता चेत् एषा उन्मुखता अस्ति, उच्च कोटिकांतरमुखता। अर्थात तस्य उन्मुक्त अर्थात उच्च कोटिकम, उच्च कोटिक उन्मुखता। उन इत्युक्ते उच्च कोटिकम, मुखता इत्युक्ते प्रत्यगात्मानं प्रति तस्य गतिः। अर्थात एतावता किमासीत्, मनः बहिः गच्छति स्म, इन्द्रियाणि स्वीकृत्य गच्छति स्म, अथवा एकम् इन्द्रियं बहिः गच्छति, मनः पृष्ठतः गच्छति, मनः गच्छति, बुद्धिरपि तत्र तिष्ठति। इतः परं किमस्ति, इन्द्रियाणां बहिर्गमनं निषिद्धं, मनसः बहिर्गमनं निषिद्धं। न इन्द्रियाणि मनः स्वीकृत्य गच्छन्ति, न च मनः इन्द्रियाणि स्वीकृत्य अथवा इन्द्रियं स्वीकृत्य गच्छति। इदानीं बहिर्गमनं निषिद्धम्, इदानीम् अन्तः एव तस्य गतिः। अन्तः गतिः इत्युक्ते अन्तः तो विद्यमानं केवलम् अहमेव अस्मि मुख्यतः। यतोहि नेति नेति इति प्रक्रियायाः आरम्भः अस्ति। नाहम् इन्द्रियाणि, नाहं देहः, नाहं मनः, नाहं बुद्धिः इति प्रक्रियया अन्ततो गत्वा अहम् इत्येव तिष्ठति। अतः अहम् इति एतद् यद् आत्मचैतन्यम् अस्ति तत्प्रति एव तस्य निरन्तरं चिन्तनं, तदेव अस्ति तस्य आत्मानं प्रति गतिः, प्रत्यक् प्रवणता इत्यर्थः। भगवद्गीतायाम् उच्यते एतत् कथं प्राप्यते इति, श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियम्। इत्युक्ते एतन्निमित्तं प्रप्रथमं श्रद्धा, यथा अस्माभिः उक्तं श्रद्धावान् अस्ति चेत् एतत् ज्ञानं प्राप्तुं शक्नोति। तत्र किमस्ति, तत्परता इत्युक्ते प्रथमं सः श्रद्धावान् भवेत्। श्रद्धावान् इत्युक्ते आचार्येषु शास्त्रेषु तस्य महती श्रद्धा, महान् विश्वासः, तत् श्रद्धाम् आवहति। अनन्तरं तदर्थं तत्परता अर्थात ज्ञान प्राप्त्यर्थं तस्य उत्सुकता भवेत्, तत्परता भवेत्। पुनः एतदर्थं संयतेन्द्रियः इति एतानि त्रीणि विशेषणानि सन्ति। संयतेन्द्रियः इत्युक्ते विषयेभ्यः यस्य इन्द्रियाणि निवृत्तानि भवन्ति तदेव सः एव संयतेन्द्रियः अस्ति। एवम् एतदस्ति चेत् एतावता एते अंशाः तेन तस्य समीपे सन्ति, अस्माकं समीपे सन्ति चेत् अस्माभिः एतस्मिन् मार्गे इत्युक्ते ध्यानं प्रति अग्रे गन्तुं शक्यते। एतत् प्राप्तं चेत् इदानीम् आचार्यः यत् वदति, शास्त्राणि यत् वदन्ति, उपनिषत् यत् वदति, यस्य सिद्धान्तस्य प्रतिपादनं करोति तस्य सिद्धान्तस्य अस्माकं बुद्धौ प्रवेशः सम्भवति। अतः तस्य सिद्धान्तस्य प्राप्तिः इत्युक्ते तेन सिद्धान्तेन अर्थात श्रवणं यदा कृतं भवति तेन श्रवणेन ज्ञानं निश्चयेन भवत्येव। श्रवणेन ज्ञानं भवति, परन्तु एतत् ज्ञानं कीदृशम् अस्ति, एतत् ज्ञानं संशय पुरस्सरम् अस्ति, संदेहयुक्तम् अस्ति। अतः संशय निराकरणाय, संशय पुरस्सरम् इत्युक्ते आचार्याणां शास्त्राणां कथनं मम अनुभवः द्वयोः मध्ये संगतिः न प्राप्यते। एकवारम् एकः सत्संगी आसीत्, सः एवमेव वेदान्तश्रवणं करोति स्म। तस्य गृहे तस्य केचन अतिथयः आगताः।
बहु निकटवर्तिनः अतिथयः आसन्। तेन चिन्तितम् अहं तु स्वाध्यायी अस्मि, सत्सङ्गं करोमि, वेदान्तश्रवणं करोमि, वृथा अत्र एवमेव वार्तालापापेक्षया एतस्मै किञ्चित् उद्बोधयामि। यतोहि वारं वारं गृहमधिकृत्य पुत्रानधिकृत्य तस्य मनसि अथवा जिह्वायां सदा सर्वदा सः एव विषयः। पुत्रः एवं करोति, पुत्री एवं करोति, न शृणोति, व्यवहारः सम्यक् नास्ति, एषा एवं करोति, पुनः पत्नी वदति एषः एवम् अस्ति, न शृणोति, परस्परम् एतदेव प्रचलति, तदेव अस्मान् अपि श्रावयन्ति, एतदपेक्षया किञ्चित् सत्सङ्गं कारयामि इति धिया सः वदति। पश्यतु मित्र, एतत् सर्वं मिथ्या एव अस्ति। एतत् सर्वं मिथ्या इति श्रुत्वा तस्य महान् कोपः। कथं मिथ्या भवितुमर्हति? एषः अत्र अस्ति, किमपि किमपि वदति, मिथ्या अस्ति। पुत्रः एवं करोति, तस्य व्यवहारः सम्यक् नास्ति, मिथ्या अस्ति। कथं मिथ्या अस्ति? वयं भोजनं कुर्मः, मिथ्या अस्ति। अहम् उद्योगं करोमि, धनम् आनयामि, तस्मादेव जीवनं प्रचलति, मिथ्या अस्ति। कथं मिथ्या अस्ति? एवं 10 प्रश्नान् करोति। किम् उत्तरम् अस्माकम्? अर्थात् एकत्र आचार्यः वदति ब्रह्म सत्यं जगन्मिथ्या, जीवो ब्रह्मैव नापरः। आचार्यः वदति, अस्माकम् अनुभवः ब्रह्म सत्यं भवतु, मम किमपि प्रॉब्लम् नास्ति। जगन्मिथ्या कथं भवितुमर्हति? भोजनं न करोमि चेत् बुभुक्षा न गच्छति। ब्रह्म सत्यं भवतु, भवान् वदति तद्विषये मम किमपि प्रॉब्लम् नास्ति, समस्या नास्ति, ब्रह्म सत्यं, परन्तु जगन्मिथ्या कथं भवितुम्? पुनः जीवो ब्रह्म एव इति कथं भवति? ब्रह्म तु कीदृशम् अस्ति? न तस्य जन्म, न तस्य मरणं, न रोगाः, न विकाराः, न दुःखं, सदा सुखं, सुखस्वरूपम् इति, ज्ञानस्वरूपम् इति, सर्वव्यापकम्। मया तु इतः कार्यालयपर्यन्तं गन्तुं घण्टाद्वयम् अपेक्षते। सः तु सर्वत्र अस्ति, सर्वव्यापकः अस्ति। कथम् अहं ब्रह्म एकः एव कथं भवितुं शक्यते? इत्युक्ते इति भेदः एतदेव अस्ति संशयः। अतः वारं वारं शास्त्रश्रवणानन्तरं संशयस्य समाधानम् आवश्यकमस्ति। बाह्य संशयानां समाधानं यदा भवति, बाह्य संशय समाधान प्राप्त्यनन्तरं पुनः स्वस्य अंतर्भूत समस्याः सन्ति। अंतःकरणानां मनः बुद्धिः, मनसः धर्माः सुखं दुःखं, बुद्धेः धर्मः बुद्धिमान् अथवा मूर्खः अथवा अन्य रूपेण, तथैव इन्द्रियाणां धर्मः अहं बधिरः मूकः, देहस्य धर्मः अहं बलवान् अहं निर्बलः अशक्तः स्वस्थः अस्वस्थः, एतान् सर्वान् धर्मान् अधिकृत्य व्यवहारः क्रियते खलु। अतः तत्र तेषां तस्मिन् तत्र बुद्धिः, एषा बुद्धिः नाहं देहः इति बुद्धिः। नाहं देहः इति वदामि, अनन्तरं हॉस्पिटल गच्छामि, नाहं देहः इति वदामि, प्रातः चायम् आवश्यकम्, अल्पाहारः आवश्यकः। इत्युक्ते यत्किमपि आवश्यकमस्ति तद् देहपरिपालनाय, वस्तुतः मयि तु सा आवश्यकता न वर्तते। अतः अनावश्यकवस्तूनां प्राप्त्यर्थं प्रयासः नापेक्षितः। अत्यावश्यकमदस्ति देहधारणाय, भवतु एकं वस्त्रम् आवश्यकं, भवतु 10 शाटिकानाम् अथवा 10 पैंट शर्ट युतकं किमर्थम् इति विचारं कर्तुं शक्नोति। आहत्य एवमेव तस्य जीवने परिवर्तनम् आगच्छति। आहत्य एते ये संशयाः भवन्ति, सन्देहाः भवन्ति, तेषां निराकरणाय
वारं वारं श्रुतं यत् शास्त्रं तस्य आलोडनं क्रियते। एतत् कृतं चेत् इतोपि देहाध्यासः बहु दृढः अस्ति, विपर्ययः इति उच्यते। देहाध्यासस्य दृढता मुख्यविपर्ययः अस्ति। अतः विपर्ययनाशाय निरन्तरम् अभ्यासः ध्यानस्य आवश्यकः भवति। तदर्थं प्रयासः इत्युक्ते एतदर्थम् अग्रिमसोपानं किमस्ति? तत्त्वमस्यादि वाक्यार्थ परिज्ञानम्। तत्त्वमस्यादि वाक्यानि यानि महावाक्यानि सन्ति तेषां वाक्यानां परिज्ञानं। परि इत्युक्ते परितः, सम्बन्धात्, पूर्णतया एतादृशवाक्यानां विमर्शः। तेन जीव ब्रह्मात्मैक्य बोधः संभवति। उपाधिमधिकृत्य ऐक्यं न कदापि संभवति। मूल स्वरूपं स्वीकृत्य एव ऐक्यं संभवति। एतत् ज्ञानं तदा एव भवति विचारेण। अतः तत्त्वमस्यादि वाक्यानां परिज्ञानं, परितः आलोचनं, महावाक्यानां विचारः, जीव ब्रह्म ऐक्यम् इति भवति। एवं अखंड बोधः प्राप्यते। ऐक्य बोधः इत्युक्ते अखंड बोधः प्राप्यते। यदा अखंड बोधः प्राप्यते तदा अखंड बोधानन्तरम् अग्रिम सोपानं किमस्ति? अविद्योच्छेदः। तस्मादेव अज्ञान निवृत्तिः भवति। अविद्यायाः उच्छेदः। अविद्यायाः उच्छेदः इत्युक्ते अविद्या तस्य परिवारः अस्ति, परिवारेण सह अविद्या, केवलम् अविद्या न, अविद्यायाः परिवारेण सह उच्छेदः भवति। यथा वृक्षं कर्तयति चेत् वृक्षः समाप्तः, परन्तु तस्य मूलम् अस्ति चेत् पुनः अपरः वृक्षः, अथवा बीजम् अस्ति चेत् पुनः अपरः वृक्षः। अतः सबीजं समूलम् अविद्यायाः नाशः भवति। अविद्यायाः नाशः भवति इत्युक्ते ज्ञानोत्पत्तिद्वारा एव अविद्यानाशः अज्ञाननाशः संभवति। तदेव उच्यते तस्य साक्षात्कारः। इत्युक्ते अविद्या अस्ति नास्ति न च भविष्यति न च आसीत् इति बोधः। कथमिति? स्वरूपबोधानन्तरम् अरे अहो अहं यस्मिन् जगति यस्मिन् संसारे अहमेवं चिन्तयामि स्म, वस्तुतः एतत्तु इत्युक्ते अहं मम स्वरूपतः तु पूर्वमपि आसमेव, इदानीमपि अस्मि, अग्रे अपि एवमेव। ब्रह्म आत्मा चैतन्यम् एतत्तु सत्स्वरूपं, चित्स्वरूपं, आनन्दस्वरूपं। न कदापि ज्ञानाभावः, अर्थात् ज्ञानस्य भावः नास्ति चेत् अज्ञानं कथम् उद्भवति? न च कदाचिदपि अस्तित्वस्य अभावः। सदा सर्वदा अस्ति चेत् नास्ति इति कथं वक्तुं शक्यते? अथवा न भविष्यति इति कथं वक्तुं शक्यते? अतः आचार्याः वदन्ति तत्त्वमस्यादि वाक्योत्थ सम्यक् धीः जन्म, सम्यक् धी जन्म महत्रतः। तत्त्वमस्यादि वाक्योत्थ सम्यक् धी जन्म मात्रतः अविद्या सह कार्येण नासीदस्ति भविष्यति। इत्युक्ते तत्त्वमस्यादि महावाक्यानां सम्यक् यदा बोधः प्राप्यते, ऐक्यबोधः भवति। सम्यक् धी इत्युक्ते जीव आत्मनोः, आत्म अथवा जीव परमात्मनोः, जीव च ब्रह्मणोः सम्यक् यदा ऐक्यबोधः भवति, ब्रह्म एव एतत् स्वरूपेण एवं सर्वं प्रतीयते, मायायाः कार्यमस्ति, मिथ्यैव प्रतीतिः इति तस्य यदा बोधः भवति तदा अज्ञानम् अविद्या सह कार्येण, इत्युक्ते अविद्या काम कर्म संपूर्णं मूल सहितं परिवार सहितं अविद्यायाः उच्छेदः भवति। यदा उच्छेदः भवति तदा किम् अवबुध्यते? अरे रे
मयि अज्ञानं न तु पूर्वं कदापि आसीत् न च इदानीम् अस्ति न च अग्रे भविष्यति एतत्तु मया आरोपितम् इति एवं भ्रमेण एतत् जातमिति तस्य बोधः भवति एवं अपरोक्ष ब्रह्म स्वरूपावस्थानं तेन प्राप्यते सा स्थितिः भवति अन्ततो गत्वा अन्ते ततः च तस्मात् अन्तिमं सोपानम् अस्ति स्वात्मनि एव अवस्थानं तस्य भवति एषा या स्थितिः एतां स्थितिं प्राप्तुं ध्यान प्रक्रियायाः कार्यं भवति अतः एतदर्थमेव आचार्यः एतां स्थितिम् आनेतुम् अग्रे भगवान् शंकराचार्यः वदति किं वदति समाधिं सर्वदा कुर्यात् कुत्र हृदये अथवा बहिः अग्रिमम् अनन्तरं पश्यामः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ धन्यवादः स्वामिन् धन्यवादः स्वामी। धन्यवादः स्वामी। धन्यवादः स्वामीजी। यस स्वामीजी प्रणमामि स्वामिनः धन्यवादः। ओम नारायण प्रणमामि स्वामिन्। ओम नारायण नारायण धन्यवादः स्वामीजी। ओम प्रणमामि स्वामी। ओम प्रणामि। महोदय अत्र मम तु लघु संशयः कथम् इत्युक्ते हृदये वा अथवा बहिः इति दत्तमस्ति तदर्थम् अष्टाङ्गयोगे विद्यमान बहिर् यद्यत् क्रियते तादृशम् इति स्वीकरणीयं वा हृदये वा अथवा बहिः इत्यस्य वदामः अग्रे तस्मिन् विषये आगच्छति ओ षड्विधं ध्यानमत्र दर्शयति अस्तु षड्विधं ध्यानमिति दर्शयति तत्र हृदये इति त्रिविधं बहिः इति त्रिविधम् इति कृत्वा पुनः शब्दभेदेन दृश्यभेदेन इति अन्तः बहिः उभयमपि भवति तद् दर्शयति अतः अत्र किञ्चित् ध्यानार्थं बहु विस्तृतं विवरणमत्र अग्रिमश्लोकैः क्रियते पश्यामः तत्र चर्चा अस्तु महोदय तद् जानीमः चेत् किञ्चित् शान्ततया उपविश्य तत् कर्तुं तदर्थमेव आचार्यः पूर्वमेव दृष्टवान् अस्माकम् एते शिष्याः एवमेव एतत् नावगच्छेयुः अतः मया वक्तव्यं ते जानन्ति चेत् कर्तुं शक्नुवन्ति अतः तैः लिखितं सर्वम् अस्माकं कृते अस्तु ते तु देशकारः इति वक्तुं शक्यते सम्यक् उपायः एव महोदय अस्माकं कृते स्पून् फीडिङ्ग् सदृशं भवति एव आवश्यकमेव धन्यवादः आचार्याः परम कारुणिकाः तेषां करुणा एव एकैकं लघु लघु अंशं स्वीकृत्य तैः विस्तृता चर्चा क्रियते समानकरण अस्माकम् आचार्यं प्रति अपि वयं दृष्टम् एवम् अस्माकं मम ग्रहणं किञ्चित् स्पून् मात्रमेव अस्ति तावदेव अहं वदन् अथाह अस्ति शास्त्रसागरः करुणामयी भवति चेत् तदेव पर्याप्तं महोदय करुणापूर्णव्यवहारः करुणामयी चिन्तना एवं भवति चेदेव तद् अहं प्राप्तवती भवन्तं यदा भवद्भिः यदा सम्पर्कः अभवत् समीपे यदा आगतवती तदा अहम् अनुभूतवती तदर्थमेव वदामि सम्पूर्ण परमकरुणा प्राप्ता इति
तद् पर्याप्तम् इति चिन्तयामि। तादृशम् अस्ति चेत् अवगमनं स्वीकरणं स्वाभाविकं सरलं भवति इति एव। तदर्थं धन्याः वयम्। एव प्रभु कृपा सदा सर्वदा भवतां सर्वेषाम् उपरि भवेत्। अस्तु, मिलामः। स्वामीजी, हाँ। प्रथमं चत्वारः सोपानं बहिरङ्गसाधना अस्ति अष्टाङ्गयोग, अनन्तरचत्वार अन्तरङ्गसाधना तदेव उच्यते न? सत्यम्। अत्र इदानीं यानि 13 साधनानि उक्तानि एतेष्वपि तथैव अस्ति। पञ्चसाधनाः तु बहिरङ्गसाधनाः सन्ति, तदनन्तरम् अन्तरङ्गसाधनाः। अस्तु अस्तु, धन्यवादः। अस्तु, तर्हि मिलामः।